कैलासशैलोद्भवं केयूरं कमलापतिं कलशजं कुर्वन्तु वां मङ्गलम् सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना लक्ष्मीनारायण ध्यान सावधाना नरशंभुडो डमरुडो शंभुंडिडो वल्लभो डेडाकारुडाम्बुजाक्षगहनो यस्मिन् रुडां डुण्डृगाः डिम्भं कुम्भटिकापडिम्बगहनो डेकारयो डिण्डियो डोलाडुण्डुगुडुण्डभाण्डनिलयं कुर्वन्तु वां मङ्गलम् सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना लक्ष्मीनारायण ध्यान सावधाना स्वस्तिष्ठानीति सहस्राणां द्विजगुरुदैवत्यानां पुरोहोत हुतवः दण्डधरणिशाचरपाशपानि समेरण वैश्रवण शशिशेखराणाम् आयुष्मतः कमलासनस्य सकलदुरितनिवारणस्य लक्ष्मीनारायणस्य आद्यन्तरहितस्य गौरी मनोवल्लभस्य तेजस्विनः सवितुः प्रज्ञा गुरोः सुरगुरोः सर्वयजस्सामाथर्वणवेदानां शिक्षा व्याकरणादिवेदाङ्गानां धर्मशास्त्रपुराणन्याय वैशेषिकपाठप्राभाकरयोगसाङ्ख्यवेदान्तानां जगन्मायाविलासस्य सच्चिदानन्दविग्रहस्य परब्रह्मणः भूकिरणकलापरिपूर्णयोश्चन्द्रसूर्ययोः त्रयस्त्रिंशत्कोटिदेवतानां रमणीयभूषणानां गीर्वाणतरुणीनां धर्मपत्नी समन्वितानां विद्वद्ब्राह्मणानां श्री विनायक प्रसादेन अनयो दम्पत्यो इक्षुक्षीरदधिमधुकृतगोरोचन जीरक गुडहरिद्रादि द्रव्यानि सर्वौषधयः सर्वसस्यानि मङ्गलकराणि भवन्तु तिथिवार नक्षत्र योग करण मुहूर्त लग्नो रात्रे कान्नवांश द्वादशांश त्रिंशदंशका निरन्तरमनुकूला शुभा शोभना अस्य विवाह मुहूर्तस्य सुतिथिं सुवारं सुनक्षत्रं सुयोगं सुकरणं सुचन्द्रताराबलं कल्पयन्तु सर्वे ग्रहाः सनक्षत्राः सुप्रीताः सुप्रसन्नाः शुभ एकादश स्थान फलवरदा भवन्तु।